नदीस्तोत्रं प्रवक्ष्यामि सर्वपापप्रणाशिनीं भागीरथी वाराणसी यमुना श्रीसरस्वती पल्गुनी चौणभद्रा च नर्मदा गण्डकी तथा गया प्रयाग सरयू त्रिवेणी मणिकर्णिका कृष्णवेणी भीमनती गौतमी पापनाशिनी अविनाशी अयोध्या गंगा तुंगभद्रा मलाबः कावेरी सिंधु कपिला ताम्रवर्णे हरिद्मुखा कुमुद्वती हेमवती हृतमाला हरतमुगा मंजरी तपती सैव सीता अळगनन्दिनी सिद्धात्रिगिरिसिंहाद्रि पुण्डरीकसमुद्भवं स्वामी पुष्करणी चैव नित्यपुष्करणी तथा चन्द्रपुष्करणी चैव हेमपुष्करणी तथा कालेश्वरीं वेगवतीं गोमुखं गोमतीनतीं कौमोदकीं गुरुक्षेत्रं बद्री द्वारकी तथा शाळग्रामं च केदारं नरनारायणाश्रमं बृन्दावनं च मथुरा हरिद्वारं च गोकुलं कनकासलं च कैलासं हिमयं चक्रवाळगं कविं च पादमवेदपादं नन्दिपादां च सन्नदीम् अकोपिलं जगन्नाथं वेङ्कटागिरिसन्नदीम् अयोध्या सेतुमथुरा श्रीमुष्णं रङ्गमन्दिरं श्रीकाकुळञ्जं श्रीकूर्मं पाण्डुरङ्गं कपिस्थलं पुष्पाकरं तथा काञ्ची अनन्तं च जनार्दनं पञ्चक्षेत्रं हस्तिगिरिं श्वेताद्रिवृषभाचलम् अवन्तीं नगरीं माया श्रीशैलं कुम्भकोणगं क्षीराब्दी कृष्णतीर्थं च दक्षिणद्वारकी दता सुब्रह्मण्यं विरूपाक्षं रुद्रपादाञ्चनूपुरं पम्बाधीरं शुचिपतिं कालहस्तीं महानदीं कन्याकुमारी वेदपुरीं काश्मीरं चित्रकूटकं शङ्करनारायणं चैव वैकुण्ठं पापनाशनं वेदारण्यं पञ्चनदं गौरी मायूरदर्शनं सायावनं च श्रीवाञ्चं श्रीनिवासं निवासितम् आदिनाथजगद्विन्तं कालमेघं सकुन्दलं हालास्यनगरीं दृष्ट्वा अतिपापविमोचनं ब्रह्मोपेन्द्रगिरिं चैव गोमतीं वैष्णवीं तदा नारदीयमिति स्तोत्रं नदीस्तोत्राणि जीवकः प्रातःकाले पठेन्नित्यं स्नानकाले विशेषतः कोटिजन्मकृतं पापं विष्णुसायुज्यमाप्नुयात् पूर्वे गङ्गा पठेन्नित्यं दक्षिणे यमुनै तथा पश्चिमे नर्मदे नित्यम् उत्तरे सरयू तथा आग्नेयं ताम्रवर्णी च द्वितीयान्धसरस्वती वायुवां तुङ्गभद्रा च ईशान्यां गण्डकी तथा मध्ये कावेरिका प्रोक्तं स्नानमित्यादि आचरेत् इति श्रीनदीस्तोत्रं सम्पूर्णम्।